पवमानसूक्तम्। ॐ हिरण्यवर्णाः शुचिः पावका या सुजातः कश्यपो यास्विन्द्रः अग्निं या गर्भं ददिरे विरूपास्ता न आपशक्य स्योना भवन्तु या सागं राजा वरुणो याति मध्ये सत्यानृते अवपश्यं जनानां मधुश्च्युत शुचयोः याः पावकास्ता न आपशग् स्योना भवन्तु यासां देवां दिवि कृण्वन्ति भक्षं या अन्तरिक्षे बहुधा भवन्ति या पृथ्वीं पयसोद्धन्ति शुक्रास्ता न आपशग् स्योना भवन्तु शिवेन मा चक्षुषा पश्यतापशिवाय तनुवोपस्पृशत त्वच मे सर्वाग् अग्रिग्रं रप्सुदशुषदो हुवेवो मयि वर्चो बलमोजो निदित्त पवमानस् सुवर्जनः पवित्रेण विचर्षिणः यः पोता स पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीत्यत् अग्रे कृत्वा क्रतुगं रणु यत्ते पवित्रमर्चिषि अग्रे विततमन्तरा ब्रह्म तेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनती देव्यागात् यस्यै ब्रह्मीस्तनुवो वीतपुष्टाः तया मदन्तः साध्य माद्यैषु वयग्गस्यां पतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेर्नेशिरो मयो भूः दावा पृथ्वी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीतां बृहद्भिः सवितस्त्रुभिः वर्षिष्ठैर्देवमन्मभिः अग्रे दक्षैः पुनाहि मा येन देवा अपुनुत येनापो दिव्यकषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमा नीरद्वेति ऋषिभिः संभृतगं रसं सर्वगं स पूतमष्ट्राति स्वदितं मातरिश्वना पावमा नीर्यो अद्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधुदकं पावमानी स्वस्यन्यनीः सुददाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतङ्गहितं पावमानेर्दिशन्तु नः इमं लोकमर्तो अमुं कामार्त्य समर्दयन्तु नः देवी दैवैः समावृताः पावमानी स्वयस्ययनीः सुददाहि दुतश्रुतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतङ्गं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यमगं हिरण्यमयं तेन ब्रह्मविदावयं पूतं ब्रह्म पुनीमहे इन्द्रसुनीति सहमा पुनातु सोमस्वत्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवैदा मोर्जयन्त्या पुनातु भूर्भुवस्वः ॐ तच्चं योरा वृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्ति रस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शं नो अस्तु द्विपदेः शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः